विदुषितं विघ्नं निघ्नं जददं विश्वक्षेणं समाक्षये गोविंद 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 अद्य श्री भगवतो महापुरुषस्य आद्य ब्रह्मणा विजय प्राप्ति श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथम भादे जम्बोद्भीपे भट्टवर्षे भट्टखण्डे मेरोः अश्विन्नवर्तमाने व्यवहारके चान्द्रमानेन प्रभवादि सत्यसंवत्सराणां मध्ये श्री क्रोधे नाम संवत्सरे उत्तरायणे वसंत ऋतौ चैत्रमासे कृष्णपक्षे षष्ठीम्यायां वासरः वासरस्तु इन्दुवासरस्तायां पूर्वाषाढ़ा नक्षत्रयुक्तायां शुभ नक्षत्र शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायां अस्यां शुभदितो श्री भगवताज्ञाया भगवत्कैंकर्य रूपं श्रीमन्नारायण प्रीत्यर्थम् श्री भोग श्रीनिवास समेत श्री पद्मावती दिव्य श्री चरणारविंदयोः राजराष्ट्र अभिवृद्ध्यर्थं लोकक्षेमाभिवृद्ध्यर्थं सर्वेषां महाजनानां क्षेमश्रीरवीरविजयारोग्य अष्ट ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षचतुर्बलबलपुरुषार्थसिद्ध्यर्थम् इष्टकाम्यात्तसिद्ध्यर्थं मनोवाञ्छदाबलपूर्णबलसिद्ध्यर्थं राजद्वारे सर्वकार्यानुकूलसिद्ध्यर्थं श्रीपद्मावती परिपूर्णकटाक्षसिद्ध्यर्थं श्रीपद्मावती दिव्यश्री चरणारविन्दयोः प्रातःकाल पाञ्चरात्रागमेन कल्याणोत्सवांग आचार्यमुखेन कारयिष्ये।
धिया नन्दु विश्वायवः जातवेद पवित्रवत् पवित्रेण पुनाहिमाम् शुक्रेण देवदीद्यते अग्ने क्रत्वा क्रतो गुम्रनो यत्ते पवित्रमत्युषे अग्ने विदतमन्तरा ब्रह्मतेन पुनीमहे भाभ्याम् देवसविदः पवित्रेण सवेन च इदम् ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बक्वे स्तनवो वेदपृष्ठाः तयामुदन्तश्रधमाश्येषु वयज्ञस्यामपतजोरघीनाम् वैश्वानरो रश्मिभिर्मा पुनातो वादप्राणेनेषमयो भोः या वा पृथिवी वैसापयोभे तदावरे यज्ञे मा पुनीताम् बृहत् सविदस्त्रिभिः वरिष्ठैर्देवमन्मभिः अग्ने दक्षये पुनाहिमा येन देवा अपुनताम् येनापो दिव्यङ्गसः येन दिव्येन ब्रह्मणाम् ब्रह्म पुनीमहे प्रप्रावमाने रध्येते त्रिभिः सम्भृतकुम्रसम् सर्वगं सपोतमश्नाति श्रुतं मातरिश्वनाम् पावमानेर्योऽध्येते त्रिभिः सम्भृतकुम्रसम् तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधोदकं पावमाने स्वस्ययनेः सदघाहि वयस्वतीः त्रिभिः सम्भृतोरसः ब्राह्मणे समृतकं हिरम् पावमाने द्विषन्तु नः मल्लाकमसामम् कामान् समर्थयन्तु नः देवैर्देवैः समाभृताः पावमाने स्वस्ययनेः सदुघाहि घृतश्च्युतः ऋषभिः सम्भृतोरसः ब्राह्मणे समृतकं हिरम् येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु माम् प्राजापत्यं पवित्रम् सदोद्यामगमहिरण्मयम् तेन ब्रह्मविदो वयम् भूतं ब्रह्म पुनीमहे इन्द्रस्वनीति सहमा पुनातो सोमस्वस्यावरुणः समीच्या यमो राजा ब्रह्मणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातो भोर्भुवस्सुवः तच्छय्यो रावृणीमहे गातुं यज्ञाय गातुं यज्ञपदये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजम् शन्नो अस्तुद्विपदे सञ्चतुष्पदे ॐ शान्तिः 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 स्तोमसृजता तं पञ्चदशस्तोममध्यतौरगृणत् तौ पूर्वपक्षश्च भवताम् पूर्वपक्षं देवा अन्वसृज्यन्त अपरपक्षमन्वसुराः ततो देवा अभवन् परासुराः यं कामये तपसीयान् स्यादिति पूर्वपक्षे याजयेत् वसीयानेव भवति यं कामये तपापीयान् स्यादिति तमपरपक्षे याजयेत् पापीयानेव भवति तस्मात् पूर्वपक्षो परपक्षात् करुण्यतरः प्रजापतिर्वैनसहोता चतुर्होता पञ्चहोता षड्होता सप्तहोता ऋतवः संवत्सरः प्रजापतवैमे लोकाः एवं प्रजापतिं महोर्भूयागं संवेदाम् महोर्भूयान् भवति प्रजापतिर्देवासुरान् स इन्द्रमपीनासृजत तन्देवा अब्रुवन् इन्द्रन्नो जनयेति
सोऽब्रवीत् यथाहं युष्मागस्तपसा सृक्षि एवमिन्द्रम् जनयध्वमिति चेदपोदप्यन्त तात्मन्निन्द्रमपश्यन् तमब्रुवन् जायस्वेति सोऽब्रवीत् किं भागधेयमभिजनिष्य इति दोन् संवत्सरम् प्रजापशून् इमान् लोकानित्यब्रुवन् तम्मयिमाहुत्या प्रजनयतेत्यब्रवीत् पञ्चतरुहोत्रा प्राजनयन् यकामयेत वीरो महाजायेतेति चतुर्होतारञ्जुहुजात् प्रजापतिर्वीर्षहोता प्रजापतिरेव भूत्वा प्रजायते यजनदिन्द्रमिन्द्रियाय स्वाहेतिग्रहेण जुहोति आस्य वीरो जायते वीरगं हि देवा एतयाहुत्या प्राजनयन् आदित्याश्चाङ्गिरदस्तसु वर्गे लोके स्पर्धन्त वयं पूर्वे सुवर्गं लोकमियाम वयं पूर्व इति आदित्या एतं पञ्चहोतारमपश्यन् तं पुरा प्रातरणवाकादाग्नेर्धेजुहवः ततो वै ते पूर्वे सुवर्गं लोकमायन् यत्सुवर्गकामः स्यात् स पञ्चहोतारं पुरा प्रातरणवाकादाग्नेर्धेजुहुयात् संवत्सरो वै पञ्चहोता संवत्सरः सुवर्गो लोकः संवत्सर एवर्तुषु प्रतिष्ठाया सुवर्गं लोकमेति ते ब्रुवन्नङ्गिरसादित्यान् पार्था पवस्वभ्यो हव्यं वक्ष्याम इति छन्दस्वित्यब्रुवन् गायत्र्यान् त्रिष्टुभिजगत्यामिति तस्माच्छन्दस्सु सभ्यादित्येभ्यः आङ्गीरसे प्रजा हव्यं वहन्ति वहन्त्यस्मै प्रजाबलिम् ऐनमप्रतिख्यातं गच्छति य एवं वेद द्वादशमासाः पञ्चत्वः त्रय इमे लोकाः असावादित्य एकविकंसः एतस्मिन् वा एष श्रितः एतस्मिन् प्रतिष्ठितः एवमेतज्ञश्रुतं प्रतिष्ठितं वेद तत्येव तिष्ठति प्रजापतिरकामयत प्रजा येति स एतन्दसहोदारमुपनिषदे तेन दशधात्मानं विधाय असहोत्रादप्यता तस्य चित्तिस्रुगासीत् सिद्धवाद्यं तस्यैतावत्येव वागासीत् स चतुर्होतारं सुजताकटुः चतुर्होतारमसुजता सोमण्डत असृक्षिवा इदमिति तस्य सोमाहविरासीत् स चतुर्होत्रादप्यता सोताम्यत् स भोरिदिव्याहरत् स भूमिमसृजत अग्निहोत्रन्दर्शपोर्णमासो यजोगुंषि सद्वितीयमदप्यता सोताम्यत् स भुव दिव्याहरत् सोऽन्तरिक्षमसृजत चातुर्मास्यानि सामानि तृतीयमदप्यता सोदाम्यत् स सोवादिदिव्याहरत् स देवमसृजत अग्निष्टोममुख्यमतिरात्रमजः एतावै व्याहृतय इमे लोकाः इमान् खलु वै लोकानन प्रजा पशवच्छन्दागंसि प्राजायन्त एवमेता प्रजापते प्रथमां व्याहृति प्रजाता वेद प्रप्रजया पशुभिर्मिथुनैर्जायते स पञ्चहोतारमसृजत स हविर्नाविन्दत तस्मै सोमस्तनवं प्रायच्छत् एतत्ते हविरिति स पञ्चहोत्रादप्यत सोताम्यत् स प्रत्यङ्गबाधत सोऽसुरानसृजत तदस्या प्रियमासीत् तद्दुर्वर्णं हिरण्यमभवत् तद्दुर्वर्णस्य हिरण्यस्य जन्म तद्बीजमदप्यत सोदाम्यत् स प्राणबाधत स देवानसृजत तदस्य प्रियमासीत् तत्सुवर्णकं हिरण्यमभवत् तत्सुवर्णस्य हिरण्यस्य जन्म
एवगं सुवर्णस्य हिरण्यस्य जन्म वेद सुवर्ण आत्मना भवति दुर्वर्णस्य भ्रातृव्यः तस्मात् सुवर्णगं हिरण्यं भार्यं सुवर्ण एव भवति ऐनं प्रियं गच्छति न प्रियं सप्तः दारमसृजत सप्तः त्रैव सुवर्गं लोकमेत् नवेन स्तोमेनेभ्यो लोकेभ्यो सुरान् प्राणुदत त्रयत्रिकंसेन प्रत्यतिष्ठत् एकविकंसेन रुचमधत्त सप्तरसेन प्राजायत एवं विद्वान् सोमेन यजते सप्तः त्रैव सुवर्गं लोकमेति नवेन स्तोमेनेभ्यो लोकेभ्यो भ्रातृव्यात् प्रणुदते त्रयस्त्रिकंसेन प्रतिष्ठते एकविकंसेन रुजं धत्ते सप्तदशेन प्रजायते तस्मात् सप्तदशत्वमो न निरीहृत्य प्रजापतिर्वै सप्तदशः प्रजापतिमेव मध्यतो धत्ते प्रजाद्यै एवा वै वरुणो याजयन् सकयस्यै यस्यै देवतायै दक्षिणामनयत् कामवलीनात् ते ब्रुवन् जागृत्य प्रतिगृह्णाम तथा नो दक्षिणानमुलेष्यतीति ते व्यावृत्य प्रत्यगृह्णन् ततो वै तान् दक्षिणानावलीनात् एवं विद्वान् व्यावृत्य दक्षिणां प्रतिगृह्णाति ऐनं दक्षिणावलीनात् राजा त्वा वरुणो नयतु देवि दक्षिणेऽग्नये हिरण्यमित्याह आग्नेयं वै हिरण्यं स्वयैवेन देवतया प्रतिगृह्णाति सोमाय वासगित्याह सौम्यं वै वासः स्वयैवेन देवतया प्रतिगृह्णाति रुद्राय कामित्याह रौद्रे वै गौः स्वयैवेनान् देवतया प्रतिगृह्णाति वरुणाय स्वमित्याह वरुणो वा स्वः स्वयैवेनं देवतया प्रतिगृह्णाति प्रजापतये पुरुषमित्याह राजावत्यो वै पुरुषः स्वयैवेनं देवतया प्रतिगृह्णाति मनवे तल्पमित्याह मानवो वै तल्पः स्वयैवेनं देवतया प्रतिगृह्णाति उत्तानायाङ्गीरसायान इत्याह इयं वा उत्तानाङ्गीरसः अनयैवेन प्रतिगृह्णाति वैश्वानर्यर्चारथं प्रतिगृह्णाति वैश्वानरो वै देवतया रथः स्वयैवेनं देवतया प्रतिगृह्णाति तेनामृतत्वमस्यामित्याह अमृतमेवात्मन् धत्ते तयोदात्र इत्याह तयैवैनं कृत्वा स्वर्गं लोकं गमयति अयमह्यमस्तु प्रतिगृहीत्र इत्याह यद्वै शिवं तन्मयः आत्मन एवैषा वरेतिः तैरङ्गस्मादादित्याह प्रजापतिर्वैगः स प्रजापतये दधाति कामकामायेत्याह कामेन हि ददाति कामेन प्रतिगृह्णाति कामो दाता कामप्रतिगृहीतेत्याह कामो हि दाता कामप्रतिगृहीता कामगो समुद्रमाविशेत्याह समुद्र इव हि कामः नैव हि कामस्यान्तोऽस्ति समुद्रस्य कामेन त्वा प्रतिगृह्णामीत्याह येन कामेन प्रतिगृह्णाति प्रजेवैनममुष्मिल्लोके काम आगच्छति कामैदत्त एषादे कामदक्षिणेत्याह काम एव तद्यजमानो मुष्मिल्लोके दक्षिणामिच्छति अप्रतिगृहीतरे एवं विद्वान् दक्षिणां प्रतिगृह्णाति नृणामेवैनां प्रतिगृह्णाति अन्तो वा एष यज्ञस्य यत्र सममहः समेहं सत्परा क्रिया ऋग्भिस्तवन्ति यज्ञस्यैवान्तं गत्वा अन्नाद्यमवरुन्धते तिसृभिस्तवन्ति त्रय इमे लोकाः
येभ्य एव लोकेभ्योऽन्नाद्यमवरुन्धते वृष्टिवते भवन्ति अन्नं वै वृष्टि अन्नमेवावरुन्धते मनसा प्रस्तौति मनसोद्गायते मनसा प्रतिहरति मनैव हि प्रजापतिः प्रजापतेराप्त्यै देवा वै सर्पाः तेषां यगोराज्ञी यत्सर्पराज्ञया ऋग्भिस्तुवन्ति अस्यामेव प्रतिष्ठन्ति चतुर्होत्रेण होता व्याजष्टे कृतमनुषगुंसदिशान्त्यै अन्तो वा एष यज्ञस्य यत्र सामामहः एतत् खलु वै देवानां परमङ्गुह्यं ब्रह्म यच्चतुर्होतारः समेहग्रश्चतुर्होत्रेण्व्याजष्टे यज्ञस्यैवान्तं गत्वा परमं देवानां गुह्यं ब्रह्मावरुन्धे तदेव प्रकाशं गमयति तदेनं प्रकाशं गतां प्रकाशं प्रजानां गमयति वाचयच्छति यज्ञस्य धृत्यै यजमानदेवत्यं वा अहः धातुर्यदेवत्या रात्रिः अह्ना रात्रिं ध्यायेत् भ्रातृव्यस्यैव तल्लोकं वृङ्क्ते यद्दिवावाचं विसृजेत् भ्रातृव्यायोच्छिगंसेत् यन्नक्तं विसृजेत् रात्रिं भ्रातृव्यायोच्छिगंसेत् अधिवृक्षसूर्ये वाचं विसृजति एतावन्तमेवास्मै लोकमुच्छिगंसति यावदादित्यास्तमेति प्रजापति प्रजा असृजता आसृष्टाः समश्लिष्यन् तारूपेणानुप्राविशत् तस्मादाहुः रूपं वै प्रजापतिरिति तानाम्नानुप्राविशत् तस्मादाहुः नाम वै प्रजापतिरिति तस्मादप्यामित्रो सङ्गत्या नाम्ना चेद्भयेते मित्रमेव भवतः प्रजापतिर्देवासुरानसृजता स इन्द्रमपि नासृजता तन्देवाब्रवन् इन्द्रन्ना जनयेति स आत्मन्निन्द्रमपश्यत् तमसृजता तन्मृत्तद्बीज्यं भूत्वानुप्राविशत् तस्य वज्रः पञ्चदशो हस्त आपद्यत तेन दैयासुरानभ्यभवत् एवं वेदाम् अभिभ्रातृव्यान् भवति ते देवासुरैर्विदित्या स्वर्गं लोकमायन् ते मस्मिन् लोके व्यक्षुध्यन् ते ब्रुवन् अमुदप्रदानं वा उपजिजीविमेति ते सप्तहोतारं यज्ञं विधायास्यम् आङ्गीरसं एतेनामुत्र कल्पयेति तस्य वा इयं क्लुप्तिः यदिदं किञ्च एवं वेद कल्पते स्मै स वा अयं मनुष्येषु यज्ञः सप्तहोता अमुत्रसभ्यो देवेभ्यो हव्यं वहति एवं वेद वैनं यज्ञो नमति सोमन्यत अभिवा इमे स्माल्लोकादमं लोकं गमिष्यन्त इति स्वजद्वते हृदि दिव्याहरति तस्मात् पुत्रो हृदयम् तस्मादस्माल्लोकादमं लोकं नाभिकामयन्ते पुत्रो हि हृदयम् एवा वै चतुर्होत्रभिर्यज्ञमतन्मता ते विपाप्मना भ्रातृयेनाजयन्ता विदुवर्गल्लोकमजयन् एवं विद्वा गच्छतुर्होत्रभिर्यज्ञं तनुते विपाप्मना भ्रातृयेन जयते अविदुवर्गं लोकं जयति षड्होत्रा प्रायणीयमासादयति अमुष्मै वै लोकाय षड्होता हन्ति खलु वा एतत्सोमं यदभिशृण्वन्ति तथैवैनममं लोकं गमयति चतुर्होत्रादित्यम् यशोऽपि चतुर्होता यशदेवात्मं धत्ते पञ्चहोत्रा वसुमुपसादयति स्वर्ग्यो वै पञ्चहोता यजमानः पशुः यजमानमेव स्वर्गं लोकं गमयति
ग्रहान् गृहीत्वा सप्तहोतारं जुहोति इन्द्रियं वै सप्तहोता इन्द्रियमेवात्मं धत्ते यो वै चतुर्होत्रेण न सवनं तर्पयति तर्प्यते प्रजया वसुभिः उपैनकं सोमपीठो नमति वैष्पवमानेर्सहोतारं याचक्षीत आध्यन्दिने पवमाने चतुर्होतारम् आत्मवे पवमाने पञ्चहोतारम् यज्ञे षड्होतारम् यज्ञस्य स्तोत्रे सप्तहोतारम् अनुसवनमेवैनागस्तर्पयति तृप्यते प्रजया वसुभिः वैनकं सोमपीठो नमति एवा वै चतुर्होत्रभिः सत्रमासताम् वृद्धिपरिमितं यशस्कामाः ते ब्रुवन् यन्न प्रथमयसऋक्षात् सर्वेषान्नस्तत्सहासदिति सोमश्चतुर्होत्रा अग्निः पञ्चहोत्रा धाता षड्होत्रा इन्द्रः सप्तहोत्रा प्रजापतिर्दशहोत्रा एषागुं सोमगुं राजानय्यसात्सत् अन्यकामयता तेनापाक्रामत् तेन प्रलयमचरत् तन्देवा प्रैषमैच्छन् तत्प्रैषाणां प्रैषत्वं निवेद्भिर्न्यवेदयन् तन्निविदान्निवित्वम् आप्रीभिराप्नुवन् तदा प्रीणामाप्रीतम् तमघ्नन् तस्य यशोऽव्यगृह्णत ते ग्रहा अभवन् तद्ग्रहाणां ग्रहत्वम् यस्यैवं विदुषो ग्रहा गृह्यन्ते तस्य त्वेव गृहीताः ते ब्रुवन् यो वै न श्रेष्ठो भूत् तमवधिष्मा ನಮಃ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಅತ್ಯಂತ ವೈಭವದಿಂದ ಪಾಂಚರಾತ್ರ ಆಗಮೋಕ್ತ ಪ್ರಕಾರವಾಗಿ ಆಚರಿಸಲ್ಪಡ್ತಾ ಇದೆ. ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ಕನ್ಯಾದಾನ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯವನ್ನು ಅರ್ಚಕವರೇಣ್ಯರು ನೆರವೇರಿಸಿಕೊಡ್ತಾ ಇದ್ದಾರೆ. ತಾಯಿಗೂ ಭಗವಂತನಿಗೂ ಸೇರುವಂತೆ ಉದ್ದವಾದಂತಹ ಪುಷ್ಪಮಾಲೆಯನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಿ ಮಧ್ಯದಲ್ಲಿ ತೆಂಗಿನಕಾಯನ್ನು ಇರಿಸಿ ಕೈಯಲ್ಲಿ ಮಂತ್ರಾಕ್ಷತೆ ಹಿಡಿದು ಮಂತ್ರಗಳನ್ನು ಉಚ್ಚರಿಸಿ ಕ್ಷೀರದಿಂದ ಅಭಿಷೇಕವನ್ನು ಮಾಡ್ತಕ್ಕಂಥದ್ದು. ಕ್ಷೀರಾಭಿಷೇಕದ ನಂತರ ಮಂತ್ರಾಕ್ಷತೆಯನ್ನು ಆ ಭಗವಂತನಿಗೂ ಹಾಗೂ ತಾಯಿಗೂ ಅರ್ಪಿಸ್ತಕ್ಕಂಥದ್ದು. ಪುಷ್ಪಮಾಲೆಯನ್ನು ತಾಯಿಯ ಸಿಂಹಾಸನಕ್ಕೆ ಅರ್ಪಿಸುವಂಥದ್ದು. ಹೀಗೆ ಕನ್ಯಾದಾನ ಅನ್ನುವ ಕೈಂಕರ್ಯವನ್ನು ಮಾಡ್ತಾ ಇದ್ದಾರೆ. ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಕಾರ್ಯಕ್ರಮದಿಂದ ಈ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಆರಂಭಗೊಂಡಿದೆ. ನಿರ್ವಿಘ್ನ ಪರಿಸಮಾಪ್ತಿಗಾಗಿ ವಿನಾಯಕನ ಪೂಜೆಯ ಪರ್ಯಾಯವಾಗಿ ವಿಶ್ವಕ್ಸೇನ ಆರಾಧನೆಯನ್ನು ಮಾಡಿ ಸ್ವಾಮಿಯ ಬಲಗೈಗೆ ಕಂಕಣ ಧಾರಣೆ ಹಾಗೂ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಎಡಗೈಗೆ ಕಂಕಣ ಧಾರಣೆಯನ್ನು ಮಾಡಿಸಿರ್ತಕ್ಕಂಥದ್ದು. ಕಂಕಣ ಧಾರಣೆ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯದ ನಂತರ ನಾವೆಲ್ಲರೂ ಕೂಡ ವೀಕ್ಷಿಸ್ತಾ ಇರುವಂತಹ ದಿವ್ಯವಾಗಿರ್ತಕ್ಕಂತಹ ಈ ಕನ್ಯಾದಾನ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯವನ್ನು ನಡೆಸಿಕೊಡ್ತಾ ಇದ್ದಾರೆ. ಕನ್ಯಾದಾನದ ನಂತರ ವೇದ ಪಂಡಿತರು ವೇದ ಮಂತ್ರಗಳನ್ನು ಪಠಿಸ್ತಾ ಇರ್ತಾರೆ. ಅಗ್ನಿಯನ್ನು ಪ್ರತಿಷ್ಠೆ ಮಾಡಿ ಮಂಗಳಕರವಾದ ಮಾಂಗಲ್ಯ ಪೂಜೆಯನ್ನು ಮಾಡಿ ಸ್ವಾಮಿಯ ಕೈಯನ್ನು ಮುಟ್ಟಿಸಿ ತಾಯಿ ಪದ್ಮಾವತಿಯಮ್ಮನವರ ಕೊರಳಿಗೆ ಆ ಮಾಂಗಲ್ಯವನ್ನು ಸಮರ್ಪಣೆ ಮಾಡ್ತಕ್ಕಂತಹದ್ದು ಮಾಂಗಲ್ಯ ಧಾರಣೆ ಎಂಬುದಾಗಿ ಕರೆಸಿಕೊಳ್ಳಲ್ಪಡುತ್ತಿದೆ. ಇದೆಲ್ಲವೂ ಕೂಡ ತಾಯಿಯ ದಿವ್ಯವಾಗಿರತಕ್ಕಂತಹ ಸನ್ನಿಧಾನದಲ್ಲಿ ನಡೆಯತಕ್ಕಂತಹ ಕೈಂಕರ್ಯಗಳು. ಅದರಲ್ಲಿಯೂ ಕೂಡ ಸಕಲ ವೇದಗಳ ಆಗಮಗಳ ಅಭಿಮಾನಿನಿಯಾದಂತಹ ಆ ತಾಯಿ ತನ್ನ ಈ ಉತ್ಸವದಲ್ಲಿ ವೇದ ಪಂಡಿತರ ವೇದ ಪಾರಾಯಣ ರೂಪವಾದಂತಹ ಸೇವೆಯನ್ನು ಸರ್ವದಾ ಭಕ್ತರೆಲ್ಲರೂ ಕೂಡ ಕೇಳುವಂತೆ ಅನುಗ್ರಹಿಸಿ ನಮ್ಮೆಲ್ಲರನ್ನು ಕೂಡ ಬುದ್ಧಿಯಲ್ಲಿ ಪ್ರವೃತ್ತಿಯನ್ನು ಮಾಡುವಂತೆ ಅನುಗ್ರಹಿಸಿರುವಂತಹದ್ದು. ನಮಃ ಪದ್ಮಾವತಿ ಪದ್ಮಾವತಿ ಹೃದಯವಲ್ಲಭ ಗೋವಿಂದ ಗೋವಿಂದ. एवं वेद प्रत्येव तिष्ठति सर्वमायुरेति सोमो वै यशः एवं विद्वान् सोममागच्छति यश एवैन मृच्छति तस्मादाहुः यश्चैवं वेद यश्च न ता उभौ सोममागच्छतः सोमो हि यशः तन्त्वा वयसऋच्छतीत्याहुः यशोमे सोमं प्राहेति तस्मात् सोमे सोमप्रोच्यः यश एवैनं मृच्छति इदं वा अग्रेणैव किञ्चनासीत्
न द्यौरासीत् न पृथिवी नान्तरिक्षम् तदसदेव सन्मनो गुरुतस्यामिति तदतप्यत तस्मात् पानाद्धूमो जायत तद्भूयोदप्यत तस्मात् पानादग्निरजायत तद्भूयोदप्यत तस्मात् पानाज्योतिरजायत तद्भूयोदप्यत तस्मात् पानादर्चिरजायत तद्भूयोदप्यत तस्मात् पानान्मरीचयो जायन्त तद्भूयोदप्यत तस्मात् पानादुदारा अजायन्त तद्भूयोदप्यत तदभ्रमिव समाहन्यत तद्वास्तिमभिनते स समुद्रो भवेत् तस्मात् समुद्रस्य न पिबन्ति प्रजननमिव हि मन्यन्ते तस्मात् पशुर्जायमानादावः पुरस्ताद्यन्ति तद्दशहोतान्वसृज्यत प्रजापतिर्वैदशहोता एवं तपसो वीर्यं विद्वागस्तप्यते भवत्येव तद्वा इदमापस्सलिलमासीत् स्वरोदेत् प्रजापतिः स कस्मा अग्नि यज्ञस्य अप्रतिष्ठाया इति यदप्स्वपापद्यत सा पृथिव्यभवत् यद्व्यमृष्टा तदन्तरिक्षमभवत् यदूर्ध्वमुदमृष्टा सा द्यौरभवत् यदरोदीत् तदनयोरोदस्ता एवं वेद नास्य गृहे रुदन्ति एतद्वा येषान् लोकानां जन्म एवमेषान् लोकानां जन्म वेद नैषु लोकेष्वार्तिमाच्छति स इमां प्रतिष्ठामविन्दत स इमां प्रतिष्ठां वित्वा कामयत प्रजायेति तदपोदप्यत सोऽन्तर्वानभवत् स जघनादसुरानसृजत तेभ्यो मृण्मये पात्रेन्न मदुहत् यास्य सा तनूरासीत् तामपाहत सा च मिश्राभवत् स्वकामयत प्रजायेति स तपोदप्यत सोऽन्तर्वानभवत् स प्रजननादेव प्रजा असृजत तस्मादिमा भूयिष्ठाः प्रजननार्थेन असृजत ताभ्यो दारुमये पात्रे पयोदहत् यास्य सा तनूरासीत् तामपाहत सा ज्योत्स्ना भवत् स्वकामयत प्रजायेति तपोदप्यत सोऽन्तर्वानभवत् स उपपक्षाभ्यामेवर्तो न सृजत तेभ्यो रजते पात्रे घृतमदुहत् यास्य सा तनूरासीत् तामपाहत सोऽहोरात्रयो सन्धिरभवत् स्वकामयत प्रजायेति स तपोदप्यत सोऽन्तर्वानभवत् समुखात् देवानसृजत तेभ्यो हरिते पात्रे सोममदुहत् यास्य सा तनूरासीत् तामपाहत तदाहरभवत् एते वै प्रजापते दोहाः एवं वेद दुह एव प्रजाः दिवा वै नो भूदिति तद्देवानां देवत्वम् एवं देवानां देवत्वं वेद देववानेव भवति एतद्वा अहोरात्राणां जन्म एवमहोरात्राणां जन्म वेद नाहोरात्रेष्वार्तिमाच्छति असतोऽधिमनो सृज्यत मनः प्रजापतिमसृजत प्रजापतिः प्रजा असृजत तद्वा इदं मनस्येव परमं प्रतिष्ठितम् यदिदं किञ्च तदेतच्छोभस्य सन्नाम ब्रह्म युच्छन्ति व्युच्छन्त्यस्मै वस्यसि वस्यसि युच्छति प्रजायते प्रजया पशुभिः प्रपरमेष्ठिनो मात्रामाप्नोति य एवं वेद प्रजापतिरिन्द्रमसृजतानुजा वरं देवानां
सम्प्राहिणोत् परेहि एतेषां देवानामधिपतिरेतीति तन्देवा अब्रुवन् कस्त्वमसि वयं वै त्वच्छ्रेयागं सस्म इति सोऽब्रवीत् कस्त्वमसि वयं वै त्वच्छ्रेयागं सस्म इति मा देवा अवोचन्निति अथवा इदं तर्हि प्रजापतो हर आसीत् यदस्मिन्नादित्ये तदेनमब्रवीत् एतन्मे प्रयच्छ अथाहमेतेषां देवानामधिपतिर्भविष्यामीति कोऽहग्स्यामित्यब्रवीत् एतत्प्रदायेति एतच्छाकित्यब्रवीत् यदेतद्ब्रवीषीति को ह वै नाम प्रजापतिः य एवं वेद विदुरेणन्नाम्ना तदस्मै रुक्मं कृत्वा प्रत्यमुञ्चत् ततो वा इन्द्रो देवानामधिपतिरभवत् य एवं वेद अधिपतिरेव समानानां भवति सोमन्यत किं वा अकरमिति स चन्द्रम् आहरेति प्रालभते तच्चन्द्रमसश्चन्द्रमस्त्वं य एवं वेद चन्द्रवानेव भवति तन्देवा ब्रुवन् सुवीर्यो मर्या यथा गोपायत इति तत्सौर्यस्य सौर्यत्वं एवं वेद नैनं लभ्नोति कश्चनास्मिन् वा इदमिन्द्रियं प्रत्यस्थादिति तदिन्द्रस्येन्द्रत्वं एवं वेद इन्द्रियाप्येव भवति अयं वा इदं परमो भूदिति तत्परमेष्ठिनः परमेष्ठित्वम् एवं वेद परममेव काष्ठां गच्छति तन्देवाः समन्त्रं पर्यविशन् वसवः पुरस्तात् रुद्रादक्षिणतः आदित्याः पश्चात् विश्वे देवा उत्तरतः अङ्गिरसः प्रत्यञ्चम् साध्याः पराञ्चम् एवं वेद उपैनकं समानाः संविशन्ति स प्रजापतिरेव भूत्वा प्रजा आवयत् तास्मैनातिष्ठन्तान्नाद्याय तामुखं पुरस्तात् पश्यन्ति दक्षिणतः पर्यायन् स दक्षिणतः पर्यवर्तयतां तामुखं पुरस्तात् पश्यन्ति मुखं दक्षिणतः पश्चात् पर्यायन् स पश्चात् पर्यवर्तयतां तामुखं पुरस्तात् पश्यन्ति मुखं दक्षिणतः मुखं पश्चात् उत्तरतः पर्यायन् स उत्तरतः पर्यवर्तयतां तामुखं पुरस्तात् पश्यन्ति मुखं दक्षिणतः मुखं पश्चात् मुखमुत्तरतः ऊर्ध्वा उदायन् स उपरिष्टान्यवर्तयतां ताः सर्वतो मुखो भूत्वा वयत् ततो वै तस्मै प्रजा अतिष्ठन्तान्नाद्याय य एवं विद्वान् परिचवर्तयते निच प्रजापतिरेव भूत्वा प्रजा अत्ति तिष्ठन्तेऽस्मै प्रजा अन्नाद्याय अन्नाद एव भवति प्रजापतिरगामयत महोद्भूयात् स्यामिति स एतन्दसहोदारमुपश्यत् तं प्रायुङ्गा तस्य प्रयुक्ति महोद्भूयानभवत् यः कामयेत महोद्भूयान् स्यामिति सदसहोदारं प्रयुञ्जीत महोदेव भूयान् भवति सो कामयत वीरो महाजायेतेति सदसहोदश्चतुरहोदारं नरममीत तं प्रायुङ्गा इन्द्रो जायताम् यः कामयेत वीरो महाजायेतेति स चतुरहोदारं प्रयुञ्जीताम् आस्य वीरो जायते स कामयत वसुमान् स्यामिति स चतुरहोदः पञ्चहोदारं नरममीताम् तं प्रायुङ्गा तस्य प्रयुक्ते वसुमानभवत् यः कामयेत वसुमान् स्यामिति स पञ्चहोदारं प्रयुञ्जीताम् वसुमानेव भवति सो कामयतर्तवो मे कल्पेरण्यते स पञ्चहोदः षड्भोदारं निरममीत तं प्रायुङ्गा
तस्य प्रयुक्तिर्तवोऽस्मा कल्पन्त यः कामये तत्तवो मे कल्पेरन्निति सुषड्ढोदारं प्रयुञ्जीत कल्पन्ते स्मार्तवः सो कामयत सोमपस्सोमयाजी स्याम् आमे सोमपस्सोमयाजी जायेतेति षड्ढोदसप्तहोदारन्निरमिमीत तं प्रायुङ्क्त तस्य प्रयुक्ति सोमपस्सोमयाज्य भवत् आस्य सोमपस्सोमयाज्य जायत यः कामयेत सोमपस्सोमयाजी स्यात् आमे सोमपस्सोमयाजी जायेतेति स सप्तहोदारं प्रयुञ्जीत सोमप एव सोमयाजी भवति आस्य सोमपस्सोमयाजी जायते स वा एष वसुपञ्चधा प्रतिष्ठति तद्भिर्मुखेन ते देवा पशून् विश्वान् स्वर्गं लोकमायन् ते मस्मिन् लोके व्यक्षुध्यन् ते ब्रुवन् अमुदप्रदानं वा उपजीविमेते ते सप्तहोदारं यज्ञं विधायास्याम् आङ्गीरसं एतेनामुत्रकल्पयेति तस्य वा इयं वृत्तिः यदिदं किञ्च एवं वेद कल्पते स्मै स वा अयं मनुष्येषु यज्ञः सप्तहोता अमुत्रदभ्यो देवेभ्यो हव्यं वहति एवं वेद उपैनं यज्ञो नमति यो वै चतुर्होतॄणां निदानं वेद निदानवान् भवति अग्निहोत्रं वै दशहोतुर्निदानं दर्शपूर्णमासौ चतुर्होतुः चातुर्मास्यानि पञ्चहोतुः पशुबन्धः षड्होतुः सौम्याद्धरः सप्तहोतुः एतद्वै चतुर्होतॄणां निदानम् एवं वेद निदानवान् भवति ब्रह्मवादिनो वदन्ति किं चतुर्होतॄणां चतुर्होतृत्वमिति यदेवैष चतुर्धाहोदारः तेन चतुर्होदारः तस्मात् चतुर्होदारौ उच्यन्ते तच्चतुर्होतॄणां चतुर्होतृत्वा सोमो वै चतुर्होता अग्निः पञ्चहोता धाता शुद्धोता इन्द्रः सप्तहोता प्रजापतिर्दशहोता श्रेयोवसीय आयत्सम्भूतं भूता चित्रकेतुप्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानादपग्रस्तवन्नभिदवन् रोचमानशोभनशोभमान कल्याणाः
చూచేటి చూపులివి సొలవక చూచేటి చూపులివి प्रजापतिर्होताम् एवं चतुर्होतृणामृद्धिं वेद वृद्धात्येव येषामेवं बन्धुतां वेद बन्धुमान् भवति येषामेवं वृत्तिं वेद कल्पतेऽस्मै येषामेवमायतनं वेद आयतनवान् भवति येषामेवं प्रतिष्ठां वेद प्रत्येव तिष्ठति ब्रह्मवादिना वदन्ति दशहोता चतुर्होता पञ्चहोता षड्होता सप्तहोता अथकस्मात् चतुर्होतार उच्यन्ते इति इन्द्रो वै चतुर्होता इन्द्रः खलु वै श्रेष्ठो देवतानामुपदेशनात् एवमिन्द्रज्ञः श्रेष्ठं देवतानामुपदेशनाद्वेद वसिष्ठः समानानां भवति तस्मात् श्रेष्ठमायन्तं प्रथमेनैवानुबुध्यन्ते अयमाकन्ने अयमवासादिति कीर्तिरस्य पूर्वा गच्छति जनतामायतः अथो येनं प्रथमेनैवानुबुध्यन्ते अयमाकन्ने अयमवासादिति दक्षिणां प्रतिग्रहीष्यान् सप्तदशकर्तोपान्यात् आत्मानमेव समिन्धे तेजसे वीद्याय अथो प्रजापतिरेवैनां भूत्वा प्रतिगृह्णाति आत्मनो नाद्यै यज्ञेन मात्विज्यात् पृथगं सन्तनिर्हरेरण्य आग्नेध्रे जुहुयात् सहोदारं पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुति सर्वमेवाप्नोति अथो इयं वै पूर्णाहुति अस्यामेव प्रतिष्ठते नारायणाय विद्महे वासुदेवाय धीमहि प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा
అలమేలు మంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ వచ్చెను అలమేలు మంగ చేది విడీలు పూని బంగారు చేది విడీలు పూని శృంగారవతులు వేవేలో రాగా బంగారు చేది విడీలు పూని శృంగారవతులు వేవేలో రాగా రంగైన విల్జామరలు వీవా రంగైన విల్జామరలు వీవా మాంగల్యలీల సొంపగు జవరాలు మాంగల్యలీల సొంపగు జవరాలు వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ పలుకుల తేనియలోలుకా పలుకుల తేనియలోలుకా చెంత చిలుకలు కలకల పలుకా పలుకుల తేనియలోలుకా చెంత చిలుకలు కలకల పలుకా ప్రబల గెలుపు పావలు ముద్దుగులుక మీటి కలికి చూపుల మొనలు తడుకని చిలుక వచ్చెను అలమేలు మంగ ప్రబల గెలుపు పావలు ముద్దుగులుక మీటి కలికి చూపుల మొనలు తడుకని చిలుక వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమే